ओम श्रीकृष्ण परमात्मने नमः। अद चतुर्थोध्यायः गुणत्रय विभाग योगम நம்ம ரிவைஸ் பண்ணிக்கலாம். परं भूय प्रवक्ष्यामि ज्ञानानां ज्ञानमुत्तमं यज्ञात्वा मुनयः सर्वे परं सिद्धिमितो गताः इदं ज्ञानमुपाश्रित्य मम साधर्म्यमागताः सर्गेऽपि नोपजायन्ते प्रलयेन व्यदन्ति च मम योनिर्महद्ब्रह्म तस्मिन् गर्भं ददाम्यहं सम्भव सर्वभूतानां ततो भवति भारत सर्वयोनिषु कौन्तेय मूर्तयः सम्भवन्ति याः तासां ब्रह्म महोद्योनि रहं बीजप्रदपिता सत्त्वं रजस्तम इति गुणा प्रकृतिसम्भवाः निबध्नन्ति महाबाहो देहे देहिनमव्ययम् तत्रं सत्त्वं निर्मलत्वात् प्रकाशकमनामयं सुखसङ्गेन बध्नाति ज्ञानसङ्गेन चानघ रजो रागात्मकं विद्धि तृष्णासङ्गसमुद्भवं तन्निबध्नाति कौन्तेय कर्मसङ्गेन देहिनं तमस्तज्ज्ञानजं विद्धि मोहनं सर्वदेहिनां प्रमादालस्य निद्राभिन् सन्निबध्नाति भारत सत्त्वं सुखे सञ्चयति रजकर्माणि भारत ज्ञानमावृत्य तु तमः प्रमादे सञ्चयत्युत रजस्तमश्चाभिभूय सत्त्वं भवति भारत रजसत्त्वं तमश्चैव तमसत्त्वं रजस्तथा सर्वद्वारेषु देहेऽस्मिन् प्रकाश उपजायते ज्ञानं यदा तदा विद्या द्विवृद्धं सत्त्वमित्युत लोभप्रवृत्तिरारम्भः कर्ममणामशमस्पृहा राजस्येतानि जायन्ते विवृद्धे भरतर्षभ अप्रकाशो प्रवृत्तिश्च प्रमादो मोह एव च तमस्येतानि जायन्ते विवृद्धे कुरु नन्दन यदा सत्त्वे प्रवृद्धे तु प्रलयं याति देहभृत् तदोत्तमविदां लोकान् अमलान् प्रतिपद्यते रजसि प्रलयं गत्वा कर्मसङ्गिषु जायते तदा प्रलीनस्तमसि मूढयोनिषु जायते कर्मण सुहृदस्याहुः सात्विकं निर्मलं फलं रजसस्तु बलं दुःखम् अज्ञानं तमसः फलम् सत्त्वा सञ्जायते ज्ञानं रजसो लोभ एव च प्रमादमोहो तमसो भवतो ज्ञानमेव च ऊर्ध्वं गच्छन्ति सत्त्वस्ता मध्वे तिष्ठन्ति राजसाः जघन्यगुणप्रवृत्तिस्था अधो गच्छन्ति तामसाः नान्यं गुणेभ्यः कर्तारं यदा दृष्टानुपश्यति गुणेभ्यश्च परं वेत्ति मद्भावं सोऽधिगच्छति गुणानेतानतीत्यस्त्रीन् देहि देहसमुद्भवान् जन्म मृत्यु जरा दुःखैर्
विमुक्तो मृदमश्नुते कैर्लिङ्गैस्त्रीन् गुणानेतानतीतो भवति प्रभो किमाचारकदं चैदां स्त्रीन् गुणानधिवर्तते प्रकाशं च प्रवृत्तिं च मोहमेव च पाण्डव न द्वेष्टि सम्प्रवृत्तानि न निवृत्तानि काङ्क्षति उदासीनवदासीनो गुणर्यो न विचाल्यते गुणा वर्तन्त इत्येव यो विदष्टदि नेङ्गते समदुःखसुखस्वस्थः समलोष्टाश्मकाञ्चनः तुल्यप्रिया प्रियो धीरम् अस्तुल्यनिन्दात्मसंस्तुतिः मानापमानो योस्तुल्यं स्तुल्यो मित्रारिपक्षयोः सर्वारम्भपरित्यागी गुणातीत स उच्यते मां च यो व्यभिचारेण भक्तियोगेन सेवते सगुणान् समति दैत्यान् बहुभूयाय कल्पते ब्रह्मणो हि प्रतिष्ठाहम् अमृतस्य व्ययस्य च शाश्वतस्य च धर्मस्य सुखस्यैकान्तिकस्य च इति श्रीमद्भगवद्गीतासु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे गुणत्रयविभागयोगो नाम चतुर्दशोऽध्याय समाप्तम्। हरि ओम् श्रीकृष्ण परमात्मने